श्री गुरुभ्यो नमः हरिः श्रीमद् भागवतम कैंटो वन क्रिएशन चैप्टर 13 धृतराष्ट्र क्विट्स होम उवाच विदुरस्तीर्थयात्रायां मैत्रेयात् आत्मनो गतिं ज्ञात्वा गाधास्तिनपुरं तया वाप्तविपित्सितः यावत् कृतवान् प्रश्नान् क्षत्ता कौशारभाग्रतः जातैक भक्तिर्गोविन्दे देव्यश्चो पर रामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्र सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतशारद्वतप्रुता गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च झामय पाण्डोर् ज्ञातयः ससुता स्त्रियः प्रत्युज्झग्मु प्रहर्षेण प्राणं तन्व इभागतम् अभिसङ्घं य विधिवत् परिष्पन्घाभिवादनैः मुमुचु प्रेम बाष्पौगम् विरहौत्कण्ठ्यकातराः राजातम् अर्हयां चक्रे कृतासनपरिग्रहम् तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वतां युधिष्ठिर उवाच अपि स्मरतनो युष्मत् पक्षच्छायासमेदितान् विपद्घनाद्विषाज्ञादेर्मोचिता यत्स मातृकाः खयावृत्या वर्तितं वश् शरद्भिक्षितिमण्डलम् धीर्तानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्धीर्तभूता स्वयं विभो धीर्तीकुर्वन्ति तीर्थानि स्वान्तस्तेन गधाब्रुता अपि न सुहृदस्तात् भान्तवा कृष्णदेवताः दृष्टाश्रुधा वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यतानुभूतं क्रमशो विना यदुकुलक्षयम् नन्वप्रियं दुर्विषहं नृणां स्वयम् उपस्थितं नावेदयत्स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित्कालम् अतावात्सीत् सत्कृतो देववत्सुकं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां सुखमापहन् अभिप्रद् अर्यमादण्डं यतावद् अगकारिषु यावद्दधारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो
दृष्ट्वा पौत्रं कुलंदरं भ्रातृभिर्लोकपालाभैर् मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामद् अविज्ञातः कालपरमदुस्तरः विदुरस्तदपि प्रेत्य धृतराष्ट्रम् अभाषत राजन् निर्घं यतां शीघ्रं पश्येदं वयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एष भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनसद्योऽभियुज्येत किमुतान्यैर्दनादिभिः भितृभ्रातृः सुहृत्पुत्रा हतास्ते विगतं वयम् आत्मा च जरया ग्रस्तः परगेहम् उपाससे अन्धपुरैववधिरो मन्दप्रज्ञाश्च साम्प्रतम् विशीर्णधन्तो मन्दाग्निः सरागकपमुद्वहन् अहो महीयसी जन्तोर्जीविताशाय तापवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवते अग्निर्निसृष्टा दत्तश्च करोदाराश्च धूषिताः हृतं क्षेत्रं धनं येषां तत्तत्तैरसुभिः कियते तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वाससी इव गतस्वार्थम् इमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वैतीर उदाहृतः यस्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अतोधीचीं दिशं यातु स्मैरज्ञातगतिर्भवान् इथोर्वाक्प्रायश कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीडः छित्त्वा स्वेषु स्नेहपाशान् द्रढिम्नो निश्चक्रामभ्रातृसन्दर्शिताद्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगामसाध्वी हिमालयं न्यस्तदण्डप्रहर्षम् मनस्विनाम् इव सत्सम्प्रहारः अजातशत्रुकृतमैत्रो हुताग्निर्विप्रान्नत्वातिलघो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चावश्यत्पितरौ सौभलीं च तत्र सञ्जयमासीनम् पप्रच्चोद्विग्नमानसः खावल्गणिग्वनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्यग्वगतः सुहृते अपि मय्यकृतप्रज्ञे हतबन्धुसभार्यया आशंसमानशमलं
खंगायां दुखितो पतते पितर्युपरते पांडौ सर्वान्न सुहृदशिशून् अरक्षतां व्यसनतः पितृव्यौपगथापितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरम् अचक्षाणो न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्याम् विष्टव्यात्मानमात्मना अजातशत्रुं प्रत्यूचे प्रभोपादावनुस्मरन् सञ्जय उवाच नाहं वेदव्यवसितम् पित्रोर्बकुलनन्दन खान्दार्या वा महाबाहो मुषितोऽस्मि महात्मभिः अता जघाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्ताया विवाद्याः सानुजाभ्यर्चयन्मुनिम् युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवन्पगतापितः अम्बावाहत पुत्रार्ता वगता च तपस्विनी खर्नदार इवापारे भगवान् पारदर्शकः अतापभाषे भगवान् नारदो मुनिसत्तमः नारद उवाच मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकासफाला यस्ये मे वहन्ति बलिमीषितुः स संयुनक्ति भूतानि स एव वियुनक्ति च यता गावो नसि प्रोतास्तन्त्यां बद्धाश्च धामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीषितुः यता क्रीडोपस्कराणां संयोगविगमापि ह इच्छया क्रीडितु स्याताम् ततैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अद्रुवं वा न चोभयम् सर्वदा न हि शोच्यास्ते स्नेहात् अन्यत्र मोहजात् तस्माज्जह्यन्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाता कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणादीनो देहोऽयं पाञ्च भौतिकः कथम् अन्यांस्तु गोपायेत् सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानाम् अपदानि चतुष्पदाम् फल्गूनि तत्र महताम् जीवो जीवस्य जीवनम् तदिदं भगवान् राजन् एक आत्मात्मनां स्वद्रोक अन्तरोऽनन्तरो भाति पश्यतं माययोरुदा सोऽयम् अद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्याम् अभावाय सुरद्विषाम् निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयम् अपेक्षत्वम् भवेद्यावद् इहेश्वरः द्रुतराष्ट्रः सह भ्रात्रा
गांधार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणाम् आश्रमं गतः श्रोताभिः सप्तभिर्या वै स्वर्दुनी सप्तदा व्यदात् सप्तानां प्रीतये नाना सप्तस्रोत प्रचक्षते स्नात्वानुसवनं तस्मिन् हुत्वा चाग्नीं यताविधि अपक्ष उपशान्तात्मा स आस्ते विगतैषणः चितासनोचितश्वासः प्रत्याहृतषडिन्द्रियः हरिभावनयाध्वस्त रजःसत्त्वतमोमलः विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतम् ब्रह्मण्यात्मानमादारे घटाम्बरमिपाम्बरे त्वस्तमाया गुणो दर्को निरुद्धकरणाशयः निवर्तिता किलाहार आस्तेस्तानुर्इवाचलः तस्यान्तरायो मयि बाबूः संयस्ता किल कर्मणः स वा अद्यतनात् राजन् परतः पञ्चमेहनी खले वरं हास्यति स्वं तच्च भस्मी भविष्यति दह्यमानिग्निभिर्देहे पत्युपत्नी सहोटजे बहिस्थितापतिं साध्वी तमग्निम् अनुवेक्ष्यति विदुरस्तु तदाश्चर्यम् निशाम्य कुरु नन्दन हर्षशोकयुतस्तस्माद् खन्तातीर्थनिषेवकः इत्युक्त्वा तारुहत् स्वर्गम् नारदः सह तुम्बुरुः युधिष्ठिरोवचस्तस्य हृदि कृत्वा जहाच्युचः हरिः ॐ तत्सत्।